वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। शुद्धिकौमुदी वर्गे एषा अस्ति दशमी कक्ष्या। अस्यां कक्ष्यायां भवतां सर्वेषां स्वागतम्। पूर्वतनकक्ष्यायां वयं शुद्धिकौमुदी पुस्तके 39तमे पृष्ठे यः पांसु शब्दः अस्ति तस्य विषये परिशीलनं कुर्वन्तः आस्म। पांसु शब्दः पुंसि प्रायः बहुवचने प्रयुज्यते इति अस्माभिः ज्ञातम्। अतः मार्गः पांसुभिः आकीर्णः अस्ति तथा प्रयोगः करणीयः इति। अनन्तरमस्ति सक्तवः। तत्सम्बन्धे वाक्यं दर्शितमस्ति। यवप्रस्थं तु तं सक्तून् अकुर्वत तपस्विनः इति महाभारते आश्वमेधिकपर्वणि प्रयुक्तं किञ्चन वाक्यम् उदाहृतम् अस्ति। सक्तवः नाम कः अर्थः इति चेत् यवाः भर्जनेन धानात्वम् आप्नुवन्ति। यवानामेव भर्जनं यदा क्रियते तदा तेषां धानाः इति नाम, धानात्वम् आप्नुवन्ति। तेषां भर्जितानां यवानां धानानां चूर्णम् उच्यते सक्तवः इति। अयं शब्दः पुंसि बहुवचने प्रयुज्यते। धानाचूर्णं तु सक्तवः इति नाममालायाम् अमरकोशोऽपि वदति करम्भो दधिसक्तवः इति। अमरकोशोऽपि एवमेव वदति। अतः सक्तु शब्दः बहुवचनान्तः। कदाचित् अल्पाहारार्थं मया सक्तवः भक्षिताः, खादिताः, एवं बहुवचनप्रयोगः अस्माभिः करणीयः। अनन्तरमस्ति धाना शब्दः। इदानीमेव तस्य शब्दस्य उल्लेखः कृतः अपि। धानाः इति शब्दः। वाक्यमस्ति याज्ञिकाः धानाभिः जुह्वति, हवनं कुर्वन्ति, जुह्वति बहुवचनं। भृष्टः यवः धानाः इति उच्यते। अयं शब्दः स्त्रीलिङ्गे भूम्नि च। तथा हि अमरकोशः धानाः भृष्टयवे स्त्रियः इति। तर्हि यवानां भर्जनं कृतं चेत् अनन्तरं धानाः सिद्ध्यन्ति। अत्र इदानीं प्रसङ्गवशात् भृष्टशब्दः प्रयुक्तः अस्ति। तदा केषाञ्चित् प्रश्नः भवितुमर्हति इति कृत्वा ग्रन्थकारः भृष्टशब्दविषये काञ्चित् टिप्पणीं लिखति। भृष्टः इत्येतत् ब्रस्ज पाके इत्यस्य क्तप्रत्ययान्तं रूपम्। एतस्मिन्नेव अर्थे भर्जितशब्दः अपि अस्ति। अतः भृष्टः भर्जितः रूपद्वयमपि साधु एव। तदा तु भृजीभर्जने इत्यस्य क्तप्रत्ययान्तं रूपं तत् भर्जितं तद्रूपं। तन्मध्ये भ्रष्टशब्दः अपि अस्ति। भ्रष्टशब्दोऽपि कश्चन अस्ति। तस्य तु च्युतः, अधः पतितः इत्यादयः अर्थाः। भ्रंशु अवस्रंसने इत्यस्य
क्तप्रत्ययान्तं रूपं तत् भ्रष्टम् इत्येतत्। तर्हि व्यवहारे कथं प्रयोगं कुर्मः इति चेत् भृष्टः चणकः, भृष्टः कलायः, एवमेव भर्जितः कलायः, भर्जितः चणकः, उभयतापि प्रयोगः शुद्धः एव। भ्रष्टशब्दस्य प्रयोगः सः मार्गात् भ्रष्टः अस्ति, च्युतः अस्ति, पतितः अस्ति इत्यर्थे गोविन्दः मार्गात् भ्रष्टः अस्ति एवं प्रयोगः अपि भवितुमर्हति। भृष्टशब्दः भ्रष्टशब्दः द्वयोर्मध्ये भेदः अस्ति, अवगन्तव्यम् अस्माभिः। अनन्तरशब्दः अस्ति दशाः इति। शाटिका दशाभिः शोभते। संख्यावाचकः दशशब्दः न एषः, दशाशब्दः। शाटिका दशाभिः शोभते। दशाः नाम वस्त्रान्तभागः, वस्त्रस्य अन्तभागः, अञ्चलम् इति वयं वदामः, तस्मिन् अर्थे वस्त्रान्तभागः। सः स्त्रीलिङ्गः बहुवचनान्तः च। तथा हि कोशः स्त्रियां बहुत्वे वस्त्रस्य दशाः इति अमरकोशः। प्रयोगः कथं करणीयः इति चेत् एतस्याः शाटिकाः दशाः उत्तमाः सन्ति, एषा शाटिका दशाभिः शोभते, एवं प्रयोगः करणीयः। अग्रिमः शब्दः अस्ति आव्यः। तत्र एते केचन अप्रसिद्धाः अपि शब्दाः दत्ताः सन्ति प्रसङ्गवशात्। आव्यः इत्यस्ति ततोऽनन्तरमावीनां प्रादुर्भावः इति चरकसंहितायां कुत्रचित् कृतः प्रयोगः दर्शितः अस्ति। आव्यः इति शब्दस्य अर्थः प्रसववेदना। अयं शब्दोपि बहुवचने स्त्रियां प्रयुज्यते। बहुवचने स्त्रीलिङ्गे अस्य शब्दस्य प्रयोगः। गर्भस्पन्दनमावीनां प्रणंशः इति सुश्रुतप्रयोगः अपि अत्र उपोद्बलकः अस्ति। जानीमः तावदेव, व्यवहारे एतस्य प्रयोगः करणीयः इति नास्ति, प्रसङ्गप्राप्तम् इति कारणतः उक्तम् अस्ति एतत्। अग्रिमः शब्दः अस्ति गृहाः। इमे नो गृहाः यावत् प्रविशामि इति मुद्राराक्षसे प्रथमाङ्के प्रयोगः अस्ति। पुरतः विद्यमानं भवनं पश्यति सः, अनन्तरं वदति इमे नो गृहाः, एते अस्माकं गृहाः सन्ति, अनन्तरं प्रविशामि इति वदति। तर्हि गृहम् इति नपुंसकलिङ्गे अस्माभिः प्रयोगः क्रियते खलु इति कश्चन प्रश्नः भवितुमर्हति। पुल्लिङ्गः गृहशब्दः अपि अस्ति, किन्तु पुल्लिङ्गः गृहशब्दः बहुवचनान्तः एव। तथा हि अमरः गृहाः पुंसि च भूम्नि एव। भूम्नि नाम बहुवचने एव इति। गृहाः इति शब्दः अस्ति, पुल्लिङ्गे एव, बहुवचने एव। अतः स्वकीयं गृहम् उद्दिश्य वयम् इमे अस्माकं गृहाः इति वाक्यस्य प्रयोगमपि कर्तुं शक्नुयाम, किन्तु आवश्यकता नास्ति इति न वदामः। ग्रन्थकारः लिखति पुल्लिङ्गविशिष्टस्य गृहशब्दस्य सद्म नाम भवनं निकेतनं, तथैव कलत्रं, कलत्रं नाम पत्नी इति अर्थद्वयमपि अस्ति। सद्म इत्यपि अर्थः अस्ति, कलत्रम् इत्यपि अर्थः अस्ति। तथा हि मेदिनी
गृहाश्च पुंभूम्नि कलत्रेऽपि च सद्मनि इति वदति। गृहम् इति नपुंसकलिङ्गविशिष्टः शब्दः अन्यः अस्ति एव, यस्य प्रयोगं वयं सर्वदापि कुर्मः। एतद् मम गृहं, कार्यकर्तॄणां गृहाणि सन्ति एतानि, तः शब्दोऽपि अस्ति। तस्य न नित्यबहुवचनान्तता। तस्य प्रयोगं कुर्मः चेत् सर्वदा बहुवचनस्य प्रयोगः करणीयः इति नास्ति। अतः तस्य प्रयोगः अतीव सरलः। यत् पुल्लिङ्गशब्दोऽपि अस्ति अस्मिन्नेव अर्थे, किन्तु सः शब्दः यदि प्रयुज्यते बहुवचनत्वेन प्रयोगः करणीयः इति ज्ञापयितुं ग्रन्थकारः तमपि शब्दम् अत्र लिखितवान् अस्ति, प्रसङ्गप्राप्तम् इति कृत्वा। अतः एतत् अस्माकं गृहम् अथवा एते अस्माकं गृहाः इत्यपि प्रयोगः कर्तुं शक्यते। अनन्तरमस्ति शोभनाः गन्धाः यस्य सः सुगन्धः आपणः। शोभनाः गन्धाः यस्य सः सुगन्धः आपणः। गन्धशब्दः द्रव्यवाची अपि अस्ति, सौरभवाची केवलं न, द्रव्यवाची अपि। तदा गन्धशब्दस्य गन्धवान् इत्यर्थः। गुणवचनेभ्यः मतुपो लुगिष्टः इति लुक् प्रत्ययस्य लुक् भवति, लोपः भवति। द्रव्यवाचित्वे तस्य बहुवचनत्वं। नाम गन्धशब्दः यदा सौरभम् इत्यर्थं परित्यज्य द्रव्यवाचकं भवति तदा तस्य बहुवचने प्रयोगः करणीयः इति तात्पर्यम्। द्रव्यवाचित्वे तस्य बहुवचनत्वम्। गन्धस्तु सौरभे नृत्ये गन्धके गर्वलेशयोः स एव द्रव्यवचनो बहुत्वे पुंसि च स्मृतः इति पोषकारवचनम् अस्ति। तस्मात् अस्माभिः तथैव प्रयोगः करणीयः। एतद् सिद्धान्तकौमुदी मध्ये बालमनोरमा व्याख्यायां लिखितं वाक्यम् एतदस्ति। एतावद् लिखित्वा शुद्धिकौमुदीकारः अधः लिखति बुद्धिवैषद्याय एतानि कानिचन उदाहरणानि दर्शितानि। इदानीं यानि उदाहरणानि उक्तानि केवलम् अस्माकं बुद्धिवैषद्यं भवतु, बुद्धिविशदता भवतु इति तदर्थम् एतानि उदाहरणानि दर्शितानि सन्ति। एतेषु केषाञ्चन बहुवचनत्वम् उक्तं दृश्यते चेदपि नियतबहुवचनत्वं तु न दृश्यते क्वचित्। एकवचनत्वेनापि प्रयोगः तत्र तत्र दृश्यते। अतः बहुवचनत्वं प्रायिकं स्यात् केषाञ्चित्। इत्युक्ते केषाञ्चित् शब्दानां बहुवचनं प्रायिकं, नाम प्रायः बहुवचनं भवति। प्रायः बहुवचनं भवति इत्युक्ते कदाचित् एकवचनमपि भवितुम् अर्हति इति तात्पर्यम्। अतः प्रायिकं बहुवचनम्। अतः एतेषां प्रयोगावसरे विस्तरेण कोशादिपरिशीलनं निश्चयेन उपकारकं स्यात्। कोशपरिशीलनं कृत्वा वयम् इतोपि स्पष्टज्ञानं प्राप्य प्रयोगं कर्तुं शक्नुमः। एवं केषाञ्चित् नित्यबहुवचनत्वं यत्र अस्ति प्रायः तेषां विवरणम् उक्त्वा इदानीं ग्रन्थकारः अन्यं शब्दं स्वीकरोति परिशीलनाय। आत्मशब्दः। आत्मशब्दस्य एकवचनता। प्रथमं त्रीणि वाक्यानि दर्शितानि सन्ति। प्रथमं वाक्यमस्ति ते आत्मना कृतं कार्यं श्रेष्ठम् अमन्यन्त। द्वितीयं वाक्यमस्ति ते
स्वस्य दोषान् ज्ञातवन्तः। तृतीयं वाक्यमस्ति ताः आत्मानं धन्यम् अमन्यन्त। अत्र प्रथमे वाक्ये किं वाक्यं? ते आत्मना कृतं कार्यं श्रेष्ठम् अमन्यन्त इत्यस्मिन् वाक्ये आत्मशब्दः एकवचनान्तः, कर्तृपदं तु बहुवचनान्तमस्ति, ते इत्यस्ति, किन्तु आत्मशब्दः एकवचनान्तः अस्ति, ते आत्मना इति प्रयोगः अस्ति। द्वितीये वाक्ये स्वशब्दः एकवचनान्तः, कर्तृपदं तु बहुवचनान्तमस्ति, ते स्वस्य दोषान् इति वाक्यमस्ति। तृतीये वाक्ये आत्मशब्दः पुंसि एकवचनान्तः अस्ति, कर्तृपदं तु स्त्रियामस्ति, बहुवचनमपि अस्ति, ताः आत्मानं धन्यम् अमन्यन्त। एवं सति एतेषु वाक्येषु ते आत्मना कृतं कार्यं श्रेष्ठम् अमन्यन्त इत्यत्र आत्मशब्दस्य बहुवचन प्रयोगं कृत्वा ते आत्मभिः कृतं कार्यं श्रेष्ठम् अमन्यन्त इति वक्तव्यमासीत् वा? द्वितीयं वाक्यं ते स्वस्य दोषान् ज्ञातवन्तः इत्यत्र ते स्वेषां दोषान् ज्ञातवन्तः इति वक्तव्यमासीत् वा? ताः आत्मानं धन्यम् अमन्यन्त इति स्थाने ताः आत्मनः इति बहुवचन प्रयोगः, स्त्रीलिङ्गे तस्य प्रयोगः कर्तुं न शक्यते, अतः एवं करणीयमासीत् वा इति सन्देहः स्यात् कदाचित्। किन्तु एतेषाम् एकवचनान्तत्वेन एव प्रयोगः इति तु संस्कृतशैली। कदाचित् अस्माकं मातृभाषायां तत्र बहुवचनस्य प्रयोगः क्रियमाणः स्यात् नाम, किन्तु संस्कृतस्य शैली अस्ति अत्र एकवचनस्यैव प्रयोगः करणीयः इति। तृतीये वाक्ये कर्तृपदस्य स्त्रीत्वे बहुत्वे च सत्यपि आत्मशब्दस्य पुंस्त्वम् एकत्वं च यदस्ति तदपि युक्तमेव, एतदपि युक्तमेव उचितमेव। आत्मशब्दस्य यथा तथैव आत्मवाचिनः स्वशब्दस्यापि एकवचनान्तप्रयोगः एव साधुः। आत्मा इत्यर्थे एव स्वशब्दस्यापि प्रयोगः क्रियते। सः आत्मनः दोषः कः इति ज्ञातवान् इत्यर्थे एव सः स्वस्य दोषः कः इति ज्ञातवान् इति प्रयोगः क्रियते। अतः तस्मिन्नेव अर्थे आत्मा इत्यर्थे एव स्वशब्दस्यापि प्रयोगः क्रियते, किन्तु तत्रापि एकवचनान्तता एव साध्वी भवति। सिद्धान्तकौमुद्यामपि पंक्तिः दृश्यते आत्मवाची स्वशब्दः पुंसि एव इति प्रत्ययस्थात् इति किमपि सूत्रे। अतः इदं स्मारयितुम् इच्छामि, यदि काचित् भगिनी वाक्यप्रयोगं करोति, सा आत्मनः दोषं ज्ञातवती, तत्र आत्मशब्दस्तु पुल्लिङ्गे एव, अतः संशयः न भवति। सा स्वस्य दोषं ज्ञातवती इति प्रयोगः करणीयो वा, सा स्वस्याः दोषं ज्ञातवती इति प्रयोगः करणीयः वा? एतदनुसारं ग्रन्थकारानुसारं सा भगिनी स्यात्, माता स्यात्, सा स्वस्य दोषं ज्ञातवती इति पुल्लिङ्गशब्दस्य एव प्रयोगः करणीयः। अतः आत्मवाची स्वशब्दः पुंसि एव इति स्पष्टतया लिखितमस्ति। विशिष्य कर्तुः बहुत्वे सति आत्मशब्दः यत्र प्रयुज्यते
तत्र जागरूकता आवश्यकी। अत्र उपोद्बलकः प्रयोगः यथा मन्यन्ते सन्तमात्मानम् असन्तमपि विश्रुतम् इति महाभारते किमपि उदाहरणं दर्शितम् अस्ति। अतः वयं कदाचित् भ्रान्त्या वयं सर्वेपि आत्मानं धन्यं मन्यामहे इति स्थाने आत्मनः धन्यान् मन्यामहे इति प्रयोगः करणीयः नास्ति। तो आत्मानं धन्यान् मन्यामहे इत्यपि वक्तुं शक्यते। आत्मानं एकवचनस्य प्रयोगः करणीयः इति स्मर्तव्यम्। तदनन्तरम् अन्ये केचन शब्दाः स्वीकृताः सन्ति। पादादयः शब्दाः अवयवभूताः, भूतौ पादौ स्तः, कर्णौ स्तः, नेत्रे स्तः, एतेषां सर्वेषां पादादीनां द्वित्वं। वाक्यं दर्शितमस्ति, वयं पादाभ्यां गच्छामः, वयं कर्णाभ्यां शृणुमः, ते बाहुभ्याम् उन्नयन्ति। सो वयम् इति बहुवचनमस्ति। एकस्य जनस्य द्वौ पादौ भवतः, तो वयम् इत्युक्ते न्यूनातिन्यूनं 6 जनाः तत्र भवेयुः। वयम् इत्युक्ते न्यूनातिन्यूनं 3 जनाः भवेयुः। अतः न्यूनातिन्यूनं 6 पादाः भवेयुः। एवं सति वयं पादाभ्यां गच्छामः, वयं कर्णाभ्यां शृणुमः, ते बाहुभ्याम् उन्नयन्ति। अग्रिमः प्रयोगः श्रान्ताः वयम् अग्रतः न प्रयातः चरणौ अस्माकम्, अस्माकं चरणौ अग्रे न गच्छतः। एतेषु वाक्येषु पादकर्णबाह्वादीनां द्विवचनान्तता श्रूयते। यद्यपि एते शब्दाः बहुभिः अभिसंबद्धाः सन्ति। पादाः इति वदति चेत्, पादौ इति वदति चेत्, यद्यपि अहमस्मि, मम मित्रम् अस्ति, अन्यः कश्चन अस्ति, सर्वैः संबद्धाः सन्ति पादाः। तथापि यतः कर्तृपदं बहुवचनान्तम् अस्ति, तथापि तेषां द्विवचनान्तप्रयोगः एव लोके प्रशस्यते। तर्हि प्रशस्तः प्रयोगः कीदृशः इति चेत्, बहवः सन्ति चेदपि वयं सर्वेपि पादाभ्यां चलामः, भवन्तः वयं सर्वेपि कर्णाभ्यां शृणुमः, भवन्तः सर्वेपि हस्ताभ्यां भोजनं कुर्वन्तु। द्विवचनस्य प्रयोगः एव प्रशस्तः। एतद्विषये वामनः वदति, स्तनादीनां द्वित्वविशिष्टा जातिः प्रायेण इति। जाति एकवचनम् इति अस्माभिः पूर्वं चिन्तितम्।